विशिष्टायाम् श्रीभगवदाज्ञाय भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं श्रीभोगश्रीनिवास समेत श्रीपद्मावती दिव्यश्रीचरणारविन्दयो राजराष्ट्र अवृद्धतं लोकक्षेमावृद्धतं सर्वेषां महाजनानां क्षेमश्रेरवीरविजयारोग्य अष्ट ऐश्वर्यावृद्धतं धर्मार्थकाममोक्षचतुर्विलबलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छदाबलपुण्यबलसिद्ध्यर्थं राजद्वारि सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकालकल्याणोत्सवाङ्ग आचार्यमुखेन कारयिष्ये। उभाभ्याम् देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुणीमहे वैश्वदेवी पुनति देव्यागात् यस्यै भक्वेस्तनुवो वीतपृष्ठाः
तया मदन्तः सधमाद्येषु वयज्ञस्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु पादप्राणेन शिरोमयो भोः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञियेन पुनेता बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गशः येन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानेरध्येति ऋषिभिः सम्भृतगम् रसम् सर्वगम् सपूतमश्चाते सदितम् मातरिश्वना पावमानेर्यो अध्येति ऋषिभिः सम्भृतगम् रसम् तस्मै सरस्वती दुहे क्षीरगम् सर्पिर्मधूदकम् पावमाने स्वस्त्ययनेः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् पावमानेर्दिशन्तु नः इमम् लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम् शतोद्यामकम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्म पुणेमहे इन्द्रः सुनीते सह मा पुनातु सोमस्वस्त्या वरुणः समेत्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः अस्मन्नोर्जम् पर्वते श्रियानामध्य ओषधेभ्यो वनस्पतिभ्यो अधिसम्भृतम् पयाः कार्णयिषमोर्जम् दत्तमरुतः सग्नरराणा अश्मग्गस्ते क्षुण्मये तवोर्ग्यम् विष्मस्तन्ते सुगृच्छतो इमामे अग्न इष्टगाधेन वसन्त्वेका दश च शतञ्च सहस्रञ्च सहस्रञ्चायुतञ्च नियुतञ्च अर्बोदञ्च न्यर्बोदञ्च समुद्रश्च मध्यञ्चान्तश्च परार्धश्च एतामे अग्न इष्टगाधेन वसन्त्वमुत्र मुष्म्योः लोके ऋतवस्थरता वृधा ऋतुष्ठास्थारता वृधाः घृतश्च्युतो मधुश्च्युतो विराजो नाम कामदुग अक्षेयमाणाः समुद्रस्य त्वावकयाग्नेपर्ययामसे पावको अस्मभ्यग्ने शिवो भव हिमस्य त्वा जरायुणाग्नेपर्ययामसे पावको अस्मभ्यग्ने शिवो भव उपज्मन्नोपवेतसेवतरणदेष्वा अग्ने पित्तमपामासि मण्डो गिताभिरागये से मन्नो यज्ञम्बा भगवहर्नग् शिवङ्कृधे अपामिदन्ययनग् समुद्रस्य निवेशनम् अन्याग्नस्ते अस्मत्ता बन्धुहेतयः पावको अस्मभ्यग्ने शिवो भव अग्नेः पावकरोचुषा मन्द्रया देवजिह्वया आदेवान् वक्षि यक्षि च स नः पावकदे दिवोऽग्ने देवो इहावः
उपयज्ञ हविश्च नः पावकयायश्चितयन्त्या कृपाक्षामन्वरुच उषसो न भानुना तोर्वन्नया मन्नेतशस्य नोरण आयो घृणेन तदृषणो अजराः नमस्ते हरसे शोचिषे नमस्ते अस्त्वच्युषे अन्याग्नस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग्ने शिवो भवा नृषदेवेळप्सुषदेवेड् बर्हिषदेवेड् पानसदेवेड् स्वर्विदेवेड् ये देवा देवानां यज्ञिया यज्ञियानाग संवत्सरेणमुपभागमासते आहुतादो हविषो यज्ञ अस्मिन् स्वयं पिबन्तु मधुनो घृतस्य ये देवा देवेष्वधिदेवत्वमायन्य ब्रह्माणः पुर एतारो अस्य येभ्यो नरते पवते धाम किञ्चन नते दिवो न पृथिव्या अधिष्णुष प्राणदा अपानदा व्यानदा वर्चोदा परिबोधाः अन्याग्नस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग्न शिवो भवा अग्नस्तिग्मेन शोचिषाया सद्विश्वन्यत्रिणम् अग्निर्नो वनुते रयम् य इमा विश्वा भुवनानि जह्वदिशर्होतान्यसेदत्पितानाः स आशिषा द्रवेणमिच्छवाण प्रथमच्छदवाराव आविवेशा यज्ञस्वेदासेदधिष्ठानमारम्भाणं कथम स्वेत्कथासेद यतो भूमिं जनयन् विश्वकर्मा विद्यामौर्णोन्महिना विश्वचक्षाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् संबाहुभ्यां धमाति सम्पतत्रैर्द्याव भूमे जनयन्नेव एकः यज्ञस्वेत्मनङ्ग उष वृक्ष आशयतो द्यावा पृथिवीनिष्टचक्षुः मनीषिणो मनसा पृच्छते दुदद्यदद्यतिष्ठ भुवनानि धारयन् याते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुते मा शिक्षा सखेभ्यो हविषस्वधावस्वयजस्व तन्वं प्रधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम स नो विश्वानि हवनानि जोषत् विश्वशम्भोरवसे साधुकर्मा विश्वकर्मन् हविषा वावृधानस्वयं यजस्व पृथिवे मुतद्याम् मुह्यं त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु विश्वकर्मन् हविषा वर्धनेन प्रातारमिन्द्रमकृणोरयुध्यम् तस्मै विषः समानमन्दपूर्वेरयमुग्रो विहव्यो यथा सत् चक्षुषः पिता मनसा हि धीरो घृतमेन अजनन्नं नामाने यदेदन्ता अददृगन्धपूर्व आदित्या वा
पृथिवी अप्रथिताम् विश्वकर्मा विमानात् विहाय धाता विधाता परमोद संवृग तेषामिष्टानि समिषामदन्ते यत्र सप्तर्षीन् पर एकमाहुः यो न पिता जनिता यो विधाता धामानि वेदभुवनानि विश्वा यो देवानां नामधा एक एव तज्ञसम्प्रष्टं भुवनायन्त्यन्या त आयजन्तद्रवेणज्ञसमस्मार्षयः पूर्वे जरितारोणभुना तसोर्ते रजसि निषत्ते ये भूतानि समकृण्वन्निमाने परो दिवा पर एण पृथिव्या परो देवेभिर्सौरैर्यदस्ति काज्ञस्वद्गर्भं प्रथमं दध्र आपो यत्र देवाः समपश्यन्त पूर्वे तमेद्गर्भं प्रथमं दध्र आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पेतं यस्मिन् विश्वानि भुवनानि तस्थः न तं वेदाथय इमा जजानान्यद्विष्माकमन्तरं बभूव हारेण प्रावृता जल्प्या जासुतृपा उग्धशासश्चरन्ते विश्वकर्मा ह्यजनिष्ठ देव आदिद्गन्धर्वो अभवत् द्वितीयः पिता जनितौषधीनामपाङ्गर्भं व्यदधात् पुरुत्र शुश्रिषो वृषभो न भीमो घनक्षोभनश्चर्षहीनां संक्रन्दनो निमिष एकवीरशतज्ञसेना अजयः साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्साहध्वं युधो नर इषो हस्तेन वृष्णा स इषो हस्ते सनेशङ्गभर्वाशी सज्ञस्रष्टा स युध इन्द्रो गणेन सज्ञस्रष्टजत्सोमपाहुषद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोः मित्रान् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजन् अस्माकमेध्यविता रथानाम् बलविज्ञायस्थवीरः प्रवेरः सहस्वान् वाजे सह मान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित् गोत्रभिदं गोविदं वज्रबाहुञ्जयन्त मज्म प्रमृणन्दमोजसा इमज्ञ स जाता अनोवेरयध्वमिन्द्रज्ञ सखायो अनुसज्ञरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीर शतमन्योरिन्द्राः दुश्चवनः प्रतनाशाल युध्योऽस्माकज्ञ
सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेदु सोमः देवसेनानामभिभञ्जतेनान् जयन्तेनां मरुतो यन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानां मरुताग्निशर्ध उग्रम् महामानसां भुवनच्यवानां घोरो देवानां जयतामुदस्थात् उद्धर्षयमघवन्नायोधान्युत्सत्त्वानां मामकानां मनाज्ञसे उद्भ्रत्रहन् वाजिनां वाजिनान्युद्रथानां जयतां यन्तु घोषाः अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जायन्तो अस्माकं वीरा उत्तरे भवन्तस्मा ओ देवा अवदाहवेषु अमेषां चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्येपरेः अभिप्रेहि निर्दाहृत्स्वशोके रन्धेनामित्रास्तमसा सचन्दाम् अवसृष्टा परापदशरौ ये ब्रह्म सग्रशिते मित्रान् प्रपद्यस्व मामेषां कञ्च नोच्छेषः प्रेता जयत नर इन्द्रो वः शर्म यच्छतो उग्रावसन्तो बाहवो नाधृष्या यथा सथा असौ यासेनाः मरुतः परेषामभ्यैतेन ओजसा स्पर्धमाना ताङ्गोह ततमसा पौव्रतेन यथा मे अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमारावेशिखा एव तन्न इन्द्रो बृहस्पतिरदिति शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् पुरोर्वरीयो वरीवस्तृणोतु जयन्तं त्वानो देवा मदन्तु उदेनमुत्तरान्नयाग्ने घृतेनाहुता रायस्पोषेण सग्सृज प्रजया च बहुकृधि इन्द्रे मं प्रातरान्नयस जातनामसद्वसि समेनं वर्चसा सृज देवानां भागदा असत् यस्य कुर्मो गृहे हविस्तमग्नवर्धयत्वम् तस्मै देवा अधिब्रवन्नयञ्च ब्रह्मणस्पतिः उदुत्वा विश्वे देवा अग्ने भरन्तु चित्तेभिः स नो भव शिवस्त्वग्न सुप्रतीको विभावसः पञ्चदिशो देवेर्यज्ञमवन्तु देवी रपामतिन्दुर्मतिं बाधमानाः रायस्पोषे यज्ञपतिमा भजन्ते रायस्पोषे अधियज्ञो अस्तात् समेध्ये अग्ना अधिमामहान उग्धपत्रगेभ्यो गृभीतः
तप्तं धर्मं परिगृह्य यजन्तोर्जा यद्यज्ञमयजन्त देवाः देव्याय धर्त्रे जोष्ट्रे देवश्रीः श्रीमणशतपयोः परिगृह्य देवा यज्ञमायं देवा देवेभ्यो अध्वर्यन्तो अस्थोः वेदज्ञः विश्रमिता वेदज्ञः विश्रमितज्ञः शमिता यजध्ये तुरीयो यज्ञो यत्र हव्यमेति ततो वागा आशिषो नोजुषन्त सूर्यरश्मिर्हरिकेशः पुरस्तात् सविता ज्योतिरुदयाम् अजस्रम् तस्य पूषा प्रसवे याति विद्वान् सम्पश्यन् विश्वभुवनानि गोपाः विमान एष दिवो मध्य आस्त आपप्रिवान् रोदसी अन्तरिक्षम् स विश्वाचेरभिचक्टे घृताचेरन्तर पूर्वमपरञ्जके त्वम् उक्षासमुद्रो अरुणस्वपर्णः पूर्वस्य योनिं पितुराविवेश मध्ये दिवो निहितः पृष्णिरश्मा विचक्रमे रजसस्पात्यन्तौ इन्द्रं विश्वा अविवृधन् समुद्रव्य च सङ्गिराः रथेतमग्नरथेनां पाजानाज्ञ सत्पतिं पतिम् देवहोर्यज्ञ आच वक्षत्स्वं नहोर्यज्ञ आच वक्षत् यक्षादग्निर्देवो देवा आच वक्षत् वाजस्य मा प्रसव उद्ग्राभेणोदग्रभेत् अधा सपत्नानिन्द्रो मे निग्राभेणाधरां अकः उद्ग्राभं च निग्राभं च ब्रह्म देवा अविवृधन् अधा सपत्नानिन्द्राग्नि मे विशोचेनान् यस्यताम् क्रमध्वमग्निनानाकमुख्यज्ञहस्तेषु बिभ्रतः दिवस्पृष्टज्ञस्वर्गत्वा मिश्रा देवेभिराध्वम् प्राचे मनोप्रदिशं ब्रेहि विद्वानग्नेरग्ने पुरो अग्निर्भवेह विश्वा आशादीद्या नो विभाह्योर्जन्म देहि द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारोह मन्तरिक्षाद्दिवमारोहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगमहम् स्वर्यन्तो नापेक्षन्त आद्याग् रोहन्ति रोदसी यज्ञं ये विश्वतो धारज्ञ सुविद्वाग् सोविते निरे अग्ने प्रेहि प्रथमो देवयतान् चक्षुः देवानामुतमर्त्यानाम् यक्षमाना भृगोभिः सजोषा स्वर्यन्तो यजमाना स्वस्ति नक्तोषा सा समानसा विरोपे धापयेते शिशुमेकज्ञ समीचे द्यावाक्षमा रुक्मा अन्तर्विभाति देवा अग्निं धारयन् द्रविणोदाः अग्नेः सहस्राक्षशतमूर्धन् छतन्ते प्राणाः सहस्रम् यानाः
त्वग्साहस्रस्य राय एषिषे तस्मै ते विधेम वाजाय स्वाहा सुपर्णोऽसि गरुत्मान् पृष्ठे पृथिव्यास्येदा भासान्तरिक्षमा प्रणज्योतिष दिवमुत्तभानतेजसा दिश उद्रग्नः आजुह्वानः स्वप्रतेकः पुरस्तादग्ने स्वयोनिमासेदसाधुया अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत ताग्सवितुर्वरेण्यस्य चित्रामाहं वृणे स्वमतिं विश्वजन्याम् यामस्य कण्वो अदोहत्प्रपेनाग सहस्रधारां वयसा महीङ्गाम् विधेमते परमे जन्मन्नग्ने विधेमस्त्वमैरवरे सधस्थे यस्माद्योनेरुदारे धायजेतं व्रत्वे हविग्निषि जुहुरे समिद्धे प्रेद्धो अग्ने दीदिः पुरो नोजस्रया सूर्म्याय वेष्ठा त्वाग्नशश्वन्त उपायन्ति वाजाः अग्नेतमद्याश्वन्नस्त्वमे क्रतुन्न भद्रग्हृदि स्पृशम् हृद्यामात ओहैः चित्तिञ्जुहामि मनसा घृतेन यथा देवा इहागमन् वेदिहोत्रार्ता वृथा पत्ये विश्वस्य भूमानो जुहोमि विश्वकर्मणे विश्वाहादाभ्यज्ञ हविः सप्तते अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणे सप्तहोत्रा सप्त धात्वा यजन्ते सप्त योनिरापृणस्व घृतेन स्वाहा इच्छमानः तस्मै एतत् भागधेयमिति भागाधेयं प्रेति अयच्छन् एतत् वै अग्नेः अग्निहोत्रमित्यग्निहोत्रम् एतरिहि खलु वै एषः जातः यदिहि सर्वः चितः जाताय एव अस्मै अन्नम् अपीति दधाति सः एनम् प्रीतः प्रीणाति वसीयान् भवति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् एषः गार्हपत्य इति गार्हपत्यः चीयते अथ क्व अस्य आहवणीय इत्या आहवणीयः इति असौ आदित्यः इति ब्रूयात् एतस्मिन् हि सर्वाभ्यः देवताभ्यः जुह्वति यः एवं विद्वान् अग्निं छिनुते साक्षादिति साक्षात् एव देवताः रुध्नोति अग्ने यशस्विन् यशसा इमम् अर्पय इन्द्रावतीमिति इन्द्रावतीम् अपचितिमित्यपचितिम् इह एति वह अयं मूर्धा परमेष्ठी सुवर्चा इति सुवर्चा आह सबानानाम् उत्तमश्लोक इत्युत्तमश्लोकः अस्तु भद्रम् पश्यन्तः उपेति सेदुः अग्रे एतपः दीक्षाम् ऋषयः सुवर्विद इति सुवः विदः ततः क्षत्रम् बलम् ओजः च जातम् तत् अस्मै देवाः अभीसमिति नमन्तु धाता विधातेति विधाता परमा उत सन्दृगिति सन्दृक् प्रजापतिरिति प्रजापतिः परमेष्ठी विराजेति विराजा स्तोमा आह छन्दागुंसि निविद इति निविदः मे आहुः एतस्मै राष्ट्रम् अभीसमिति नमाम अभ्यावर्तध्वमित्यभि आवर्तध्वम् उपेति मा एति इता साकम् अयम् शास्ता
अधिपतिरित्यधिपतिः वः अस्तु अस्य विज्ञानमिति विज्ञानम् अनुसमितिरभध्वम् इमं पश्चात् अन्विति जीवाथ सर्वे राष्ट्रभृत इति राष्ट्रभृतः एताः उपेति दधाति एषा वै अग्नेः चितिः राष्ट्रभृतिति राष्ट्रभृत तया एव अस्मिन् राष्ट्रं दधाति राष्ट्रम् एव भवति न अस्मात् राष्ट्रं भ्रगुंशते यथा वै पुत्रः जातः म्रियते एवं वै एषः म्रियते यस्य अग्निः उख्यः उद्वायतीत्युत वायति यत् निर्मन्थ्यमिति निः मन्थ्यम् कुर्यात् भ्रातृव्यम् अस्मै जनयेत् सः एव पुनः परीध्य इति परीभ्यः स्वात् एव एनं योनेः जनयति न अस्मै भ्रातृव्यं जनयति तमः वै एतं गृह्णाति यस्य अग्निः उख्यः उद्वायतीत्युत वायति मृत्युः तमः कृष्णं वासः कृष्णाधेनुः दक्षिणा तमसा एव तमः मृत्युम् अपेति हते हिरण्यं ददाति ज्योतिः वै हिरण्यं ज्योतिषा एव तमः अपेति हते अथो इति तेजः वै हिरण्यं तेजः एव आत्मन् धत्ते सुवः न घर्मः स्वाहा असुवः न शुक्रः स्वाहा असुवः न ज्योतिः स्वाहा असुवः न सूर्यः स्वाहा सुवः न सूर्यः स्वाहा अर्कः वै एषः यत् अग्निः असौ आदित्यः अश्वमेध इत्यश्वमेधः यत् एताः आहुतिरित्याहुतिः जुहोति अर्काश्वमेधयोरित्यर्का अश्वमेधयो एव ज्योतिगुंषि समिति दधाति एषः ह तु वै अर्काश्वमेधीत्यर्का अश्वमेधी यस्य एतत् अग्नौ क्रियते आपः वै इदम् अग्रे सलिलम् आसीत् सः एतां प्रजापतिरिति प्रजापतिः प्रथमां चितिम् अपश्यत् ताम् उपेति अधत्ता तत् इयम् अभवत् तं विश्वकर्मेति विश्वकर्मा अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः एतां द्वितीयां चितिम् अपश्यत् ताम् उपेति अधत्ता तत् अन्तरिक्षम् अभवत् सः यज्ञः प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणम् अब्रवीत् उपेति त्वा एति अयानि इति केन मा उपैष्यसीत्युपैष्यसि इति दिश्याभिः इति अब्रवीत् तं दिश्याभिः उपैदित्युपैत् ताः उपेति अधत्ता ताः दिशः अभवन् सः परमेष्ठी प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उपेति वा एति अयानि इति न इह लोकः अस्ति इति अब्रूतां सः एतां तृतीयां चितिम् अपश्यत् ताम् उपेति अधत्ता तत् असौ अभवत् सः आदित्यः प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उपेति वा एति अयानि इति न इह लोकः अस्ति इति अब्रूतां सः परमेष्ठिनम् अब्रवीत् उपेति त्वा एति अयानि इति केन मा उपैष्यसीत्युपैष्यसि इति लोकं प्रणयेति लोकं प्रणया इति अब्रवीत् तं लोकं प्रणयेति लोकं प्रणया उपैदित्युपैत् तस्मात् अयातयाम्नीत्ययातयाम्नि लोकं प्रणेति लोकं प्रणयातयामेत्ययातयाम आहि असौ आदित्यः तान् ऋषयः अब्रुवन् उपेति वः एति अयाम इति केन नः
उपैष्यथेत्युपैष्यथ इति भूम्ना इति अब्रुवन् तान् द्वाभ्यां चितीभ्यामिति चितीभ्याम् उपायन्नित्युपायन् सः पञ्चचितीक इति पञ्चचितीकः समिति अपद्यत यः एवं विद्वान् अग्निं छिनुते भूयान् एव भवति अभीति इमान् लोकान् जयति विदुः एनं देवाः अथो इति एतासाम् एव देवतानां सायुज्यं गच्छति वयः वै यत् अग्निचिदित्यग्निचित् पक्षिणः अश्नीयात् तम् एव अग्निम् अद्यात् आर्तिम् एति ऋच्छेत् संवत्सरमिति संवत्सरम् व्रतं चरेत् संवत्सरमिति संवत्सरं हि व्रतं न अतीति पशुः वै एषः यत् अग्निः हिनस्ति खलु वै तं पशुः यः एनं पुरस्तात् प्रत्यञ्चम् उपचरतीत्युपचरति तस्मात् पश्चात् प्राङ् उपचर्य इत्युपचर्यः आत्मनः अहिंसायै तेजः असि तेजः मे यच्छ पृथिवीं यच्छ पृथिव्यै मा आपाहि ज्योतिः असि ज्योतिः मे यच्छ अन्तरिक्षं यच्छ अन्तरिक्षात् मा आपाहि सुवः असि सुवः मे यच्छ दिवं यच्छ दिवः मा आपाहि इति आह एताभिः वै इमे लोकाः विधृता इति विधृताः यत् एताः उपदधातीत्युपदधाति येषां लोकानां विधृत्या इति विधृत्यै स्वयमातृन्ना इति स्वयम् आतृन्नाः उपधायेत्युपाधाय हिरण्येष्टका इति हिरण्या इष्टकाः उपेति दधाति इमे वै लोकाः स्वयमातृन्ना इति स्वयम् आतृन्नाः ज्योतिः हिरण्यं यत् स्वयमातृन्ना इति स्वयम् आतृन्नाः उपधायेत्युपाधाय हिरण्येष्टका इति हिरण्या इष्टकाः उपदधातीत्युपदधाति इमान् एव एताभिः लोकान् ज्योतिष्मतः कुरुते अथो इति एताभिः एव अस्मै इमे लोकाः प्रेति भान्ति याः ते अग्ने सूर्ये रुचः उद्यत इत्युत यतः दिवम् आतन्वन्तीत्या आतन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वाभिः रुचे जनाय नः कृधियाः वः देवाः सूर्ये रुचः गोषु अश्वेषु याः रुचः इन्द्र अग्नि इति इन्द्र अग्नि ताभिः सर्वाभिः रुचं नः धत्ता बृहस्पते रुचं नः धेहि ब्राह्मणेषु रुचं राजस्विति राजासु नः कृधि रुचं विश्येषु शूद्रेषु मयि धेहि रुचा रुचं द्वेधा वै अग्निं छिक्यानस्य यशः इन्द्रियं गच्छति अग्निं वा आचितम् ईजानं वा आयत् एताः आहुतिरित्याहुतिः जुहोति आत्मन् एव यशः इन्द्रियं धत्ते श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्राणाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपमगस्तपन्नधितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने
सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने हरिवक्षस्थल स्थिर निवासिनी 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 सुरुचिर मंगल सुख स्वरूपिणी हरिवक्षस्थल स्थिर निवासिनी सुरुचिर मंगल सुख स्वरूपिणी सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने भव भय भंजनी भक्त जनावनी भव भय भंजनी भक्त जनावनी भावित निज गुण भव्य प्रदायिनी भव भय भंजनी भक्त जनावनी भावित निज गुण भव्य प्रदायिनी भुवि परदेवते जुहुयात् शान्तिः एव एषा अग्नेः गुप्तिः आत्मनः हविष्कृत इति हविः कृतः वै एषः यः अग्निं छिनुते यथा वै हविः स्कन्दति एवं वै एषः स्कन्दति यः अग्निं छित्त्वा स्त्रियम् उपैतीत्युपएति मैत्रा वरुण्येति मैत्रा वरुण्या आमिक्षया यजेत मैत्रा वरुणतामिति मैत्रा वरुणताम् एव उपेति एति आत्मनः अस्कन्दाय यः वै अग्निं ऋतुस्थामित्युर्तुस्था वेद ऋतुरुरुतुरित्युर्तुः ऋतुः अस्मै कल्पमानः एति प्रतीति एव तिष्ठति संवत्सर इति संवत्सरः वै एषः यत् अग्निः ऋतुस्था इत्युर्तुस्थाः तस्य वसन्तः शिरः ग्रीष्मः दक्षिणः पक्षः वर्षाः पुच्छम् शरत् उत्तर इत्युत्तरः पक्षः ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा
ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా. వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా. వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా. వచ్చెను అలమేలు మంగా వచ్చెను అలమేలు మంగా. చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా. బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా. రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా. మాంగల్యలీల సొంపగు జవరాలు మాంగల్యలీల సొంపగు జవరాలు. వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా. వచ్చెను అలమేలు మంగా. పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా. చెంత చిలుకలు కలకల పలుకా. పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా. ప్రబల గెలుపు పావలు ముద్దు గులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక. వచ్చెను అలమేలు మంగా ప్రబల గెలుపు పావలు ముద్దు గులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక. వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా. వచ్చెను అలమేలు మంగా. రంభాది సతులెల్ల చేరి రంభాది సతులెల్ల చేరి ఎదుట గంభీర గతులను మీరా. రంభాది సతులెల్ల చేరి ఎదుట గంభీర గతులను మీరా. నటనారంభములను మేలు కోరి నటనారంభములను మేలు కోరి కోలువ అంభోజాక్షుడవు వెంకటేశునొయ్యారి. అంభోజా
వెంకటేశు నొయ్యారి వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ.